ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वादिसन्धिप्रकरणं पठन्तः स्मः। अस्य प्रकरणस्य अस्माकं क्रमे द्वितीयः पाठः गतपाठः प्रवृत्तः। अस्मिन् द्वितीये पाठे वयं तत्र अतोरोरप्लुतादप्लुते इति सूत्रे विशिष्टान् विचारान् कृतवन्तः, दृष्टवन्तः, पठितवन्तः। तत्र अप्लुतात् अतः परस्य रोः उः स्यात् अप्लुते अति इति एतस्य सूत्रस्य अर्थः अस्माभिः पठितः। तत्र भो भगो अगो अपूर्वस्य योषि इति सूत्रेण यत् यत्त्वं प्राप्तं भवति तस्य यत्त्वस्य अयम् अपवादः भवति इति अपि अस्य अपवादत्वम् अस्माभिः युक्त्या प्रतिपादितं। ततश्च उत्वं प्रति ऋत्वस्य असिद्धत्वं तु न भवति इति। अतोरोरप्लुतादप्लुत इति सपादसप्ताध्यायी या वर्तते तां प्रति ससजुषोरुः इति त्रिपादी या वर्तते तस्याः असिद्धत्वं तु न भवति। कुतः? ऋत्वम् अनूद्य उत्वविधेः सामर्थ्यात्। नाम ऋत्वार्थमेव उत्वविधिः वर्तते। यदि ऋत्वम् एव असिद्धं तर्हि उत्वविधेः प्रयोजनं किं? तद्व्यर्थं स्यात् खलु। अतः व्यर्थं सद् ज्ञापयति यत् प्रकृते भवतु नाम त्रिपादी ऋत्वविधिः, तथापि तस्य विधेः ऋत्वविधेः असिद्धत्वं प्रकृते न भवति इति अस्माभिः तत्र विचारितं। ततः परं प्रथमयोः पूर्वसवर्णः इति सूत्रम् अस्माभिः पठितं। तस्य च अर्थः नाम तत्र शिव उ नाम अतोरोरप्लुतादप्लुत इत्यनेन उत्वविधानात् परं शिव उ अपि च अर्च्यः इत्यवस्थायां तत्र प्रथमयोः पूर्वसवर्णः इत्यनेन सवर्णदीर्घः पूर्वसवर्णदीर्घः प्राप्तः भवति। सः तु नापेक्षितः, अन्यथा शिवार्च्यः इत्यादीनि अनिष्टानि रूपाणि स्युः। कथं च स्युः इति अस्माभिः गते पाठे विचारितम्। एवं खलु। तर्हि तत्र अग्रे अस्माभिः तत्र तस्य प्राप्तिः प्रदर्शिता। ततः परं नादिचि इत्यनेन सूत्रेण तस्य निषेधोऽपि उक्तः। अपि च तत्र देवदत्तस्य हन्तरिहते न देवदत्तस्य पुनरुन्मेषणम् अथवा न पुनः उन्मज्जनम् अथवा पुनरुज्जीवनम् इति चेत् अयं न्यायः तु प्रकृते न प्रवर्तते। यतः देवदत्तस्य हन्ता यः वर्तते तस्य हनने जाते अथवा तस्य हनने सति देवदत्तः पुनः न उत्तिष्ठति इति सत्यम् अङ्गीकुर्मः। परन्तु देवदत्तं हन्तुं यः उद्युक्तः वा न वा, तस्य यदि हननं कृतं तर्हि तु देवदत्तः पुनः उन्मिषति एव, तस्य तु जीवनं सम्भवत्येव, तस्य तु जीवनस्य अपायो न भवति। तद्वत् प्रकृतेपि गुणः पूर्णतया न हतः भवति, परन्तु गुणं हन्तुं प्रकृतस्थले प्रथमयोः पूर्वसवर्णे सवर्णः इति सूत्रम् उद्युक्तं भवति। उद्युक्तम् एव नादिचि आगत्य हन्ति, नाम वारयति, तस्य बाधं करोति। अतः गुणः पुनः उन्मिषति। अतः शिव उ इत्यत्र शिवो अर्च्य इति स्थितिः लभ्यते। सम्यक्। शिवो अर्च्य इत्यत्रैव वयं स्मः। तत्र अपवादे निषिद्धे उत्सर्गस्य स्थितिः इति न्यायः एतन्मूलकः एव इति यद् व्याख्यात्रा पूर्वम् उक्तं, तस्य निर्देशद्वयं यत् सूत्रकारस्य स्वीकृतं वर्तते, तस्य निर्देशद्वयस्य श्रवणमात्रम् अस्माभिः एतावता कृतं वर्तते। कथं तयोः निर्देशत्वं प्रकृते सङ्घटते इति तु अस्माभिः
अग्रिमपाठे विचारयिष्यते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थम् आसीत्। अपवादे निषिद्धे उत्सर्गस्य स्थितिः इति न्यायश्च एतन्मूलक एव इति। इतः अग्रे अस्माभिः पठनीयं वर्तते। एतावांश्च विषयः अस्माभिः स्वादिसन्धिप्रकरणस्य द्वितीयपाठे गते पाठे पठितः। तदधुना तृतीयः पाठः अस्य स्वादिसन्धिप्रकरणस्य भवति तत्र आरब्धः। अतः अग्रे पठामः। किं कथयति? तौ सत् भिद्यौ ध्यौ नदे इत्यादिनिर्देशाश्चात्रानुकूलाः इत्यलम्। एवं खलु? इदम् अनयोः कथं निर्देशत्वं भवति? नाम अयं विषयः कः विषयः? देवदत्तं हन्तुम् उद्युक्तस्य हनने सति देवदत्तस्य पुनः उन्मेषणं भवति। अर्थात् गुणं हन्तुम् उद्युक्तस्य प्रथमयोः पूर्वसवर्णः इत्यस्य हनने सति नादिचैत्यनेन पुनः गुणः सावकाशः भवति, उत्तिष्ठति इति। तत् कथम् इति चेत् तद् अत्र निर्देशद्वयं भवति। तस्य अस्माभिः इदानीम् अत्र किञ्चित् अवगमनं कर्तव्यं वर्तते। तदर्थं तौ सत् इति उदाहरणे इति सूत्रे तौ इत्यस्य रूपसिद्धिः ज्ञेया। भिद्यौ ध्यौ नदे इत्यस्मिन् भिद्यौ ध्यौ इत्यस्य रूपसिद्धिः ज्ञेया। तौ इति पश्यन्तु आदौ। कः मूलशब्दः? तद् इति। कस्तस्मात् प्रत्ययः? औ इति। तद् औ त्यदादीनामः इत्यनेन तद् इत्यत्र दकारस्य अत्वं त अ औ गुणः त औ। एवं खलु? त औ इत्यवस्थायाम् इदानीं वृद्धिः विधेया। एवं खलु? परन्तु वृद्धिम् अपि प्रबाध्य प्रथमयोः पूर्वसवर्णः इति प्रवृत्तः वा न वा? तर्हि प्रकृते न यथा पूर्वमस्माभिः गुणः चिन्तितः शिवो अर्च्य इत्यत्र तद्वदत्र वृद्धिं चिन्तयन्तु। तर्हि प्रकृते वृद्धिं प्रबाध्य प्रथमयोः पूर्वसवर्णः इति आत्मनः प्रवृत्तिं कर्तुम् उद्युक्तं जातं सूत्रं। परन्तु तस्य नादिचित्यनेन निषेधः कृतः। आम्, यदि प्रथमयोः पूर्वसवर्णः इति भवति स्म तर्हि तौ इति रूपं सेत्स्यति स्म वा? न खलु? त औ इत्यवस्थायाम् अ औ अनयोः द्वयोः स्थाने पूर्वसवर्णदीर्घः आ इति भवति स्म। ता इति अनिष्टः प्रयोगः भवति स्म। तर्हि कथं वा पाणिनिः तत्र तौ सत् इति प्रयोगं कुर्यात्? सः तासत् इति प्रयोगं कुर्यात्, परन्तु तथा न खलु भवति। अतः सूत्रकारस्य इदं सूत्रम् अत्र अथवा अयं निर्देशः अत्र ज्ञापकः भवति, यत् अपवादे निषिद्धे उत्सर्गस्य स्थितिः भवति। एवं खलु? वृद्धेः अपवादः प्रथमयोः पूर्वसवर्णः, तस्य निषेधः यदा नादिचैत्यनेन कृतः तर्हि वृद्धिः पुनः प्रकृते प्रवर्तते एव इति। एवं खलु? ततः भिद्यौ ध्यौ नदे इत्यत्रापि तथैव वर्तते। तत्र भिद्य उद्ध्य अनयोः इतरेतरयोः द्वन्द्वः। भिद्य उद्ध्य गुणः भवति भिद्योध्य, ततः औ प्रत्ययः भिद्योध्य औ। भिद्योध्य इत्यत्र अकारः अस्ति अन्ते यकारात् परतः। भिद्योध्य औ। एवं खलु? भिद्योध्य औ इत्यवस्थायां प्रकृतेपि पूर्वसवर्णदीर्घः प्राप्तः। पूर्वसवर्णदीर्घः यदि स्यात् तर्हि भिद्योध्या नदे इति सूत्रं पठेत् सूत्रकारः। परन्तु तथा तेन पठितं वा? न खलु? सः तु प्रकृते वृद्धिम् एव विधत्ते। अतः तस्य प्रकृतेभिवृद्धिविधानम् इदं निर्देशकं भवति यत् भोः तत्र अपवादे निषिद्धे उत्सर्गस्य स्थितिः भवत्येव। अतः प्रकृते वृद्धिं प्रबाध्य तस्याः अपवादः उपस्थितः। कः? प्रथमयोः पूर्वसवर्णः। परन्तु तस्मिन् निषिद्धे नाम तस्य अपवादः निषेधः कृतश्चेत् तर्हि
आदिवृद्धिः भवत्येव, क्षन्तव्यः। तर्हि प्रकृतिवृद्धिः भवत्येव वृद्धिरेचि इत्यनेन। अतः भिद्योद्ध्यौ इति प्रयोगः युज्यते एव। अतः एव व्याख्याता तत्र किं कथयति, इत्यादिनिर्देशाश्चात्रानुकूलाः, नाम एतादृशाः अनुकूलाः एतादृशसिद्धान्तकथने, कीदृशसिद्धान्तकथने, अपवादे निषिद्धे उत्सर्गस्य स्थितिः इति। अपि च यत्पूर्वम् अस्माभिः प्रतिपादितमेव, यद्भोः प्रकृते न हतः वर्तते गुणः, परन्तु हन्तुम् उद्युक्तं वर्तते प्रथमयोः पूर्वसवर्णः इति सूत्रम्, वा न वा? अतः एवं रीत्या तत्र सर्वं शास्त्रम् आलोड्य निर्देशादिकं स्वीकृत्य शिष्टस्य ऋषेः व्यवहारं दृष्ट्वैव अस्माभिः तत्र निर्णयः कर्तव्यः, यत् प्रकृते देवदत्तस्य हन्तरिहते देवदत्तस्य न पुनरुन्मज्जनम् इत्यादिः न्यायः प्रकृते प्रवर्तते वा न वा इति। एवं खलु। एवञ्च एतावान् विचारः प्रकृते सम्पन्नः भवति। प्रथमयोः पूर्वसवर्णः नादिचि इति सूत्रद्वयविषयस्थः। यद्यपि अनयोः द्वयोः पुनः पुनः अग्रिमेषु प्रकरणेषु स्मरणं करिष्यते, विशेषेण शब्दाधिकारप्रकरणे। किञ्च तत्र अग्रिमेषु प्रकरणेषु तत्र अनयोः द्वयोः पूर्वसवर्णदीर्घस्य अपि च नादिचि इत्यस्य अपेक्षा नूनं भविष्यति। अतः अधुनैव किं मया वक्तुमिष्यते इति चेत्, अधुनैव एतत् सूत्रद्वयं सम्यक् बुद्धौ स्थापनीयम्। अत्रैव पठितम् अत्रैव त्यक्तम् इति यदि स्यात् तर्हि अग्रे कदाचित् क्लेशाय स्यात्। अथवा सम्यक्तया अवगत्य स्थापनीयम्, अपेक्षायां सत्यां पुनः दृष्ट्वा पुनः एतान् विचारान् अवगन्तुं यथा शक्नुयाम, स्मर्तुं च यथा शक्नुयाम, तथा यत्नस्तु विधेय एव। समीचीनम्। ततः का स्थितिः अस्ति तर्हि, गुणः जातः, शिवो अर्च्यः इति स्थितिः अस्ति। ततः कथयति अग्रे व्याख्याता, एङ् अफ् पदान्तादतीति, मूले उक्तं खलु एङ् अफ् पदान्तादति। कथयति, शिवो अर्च्य इति स्थिते ओकारस्य अकारस्य च स्थाने पूर्वरूपम् ओकारः इति। एवं खलु। एङ् अफ् पदान्तादति, पदस्य अन्ते खलु लब्धः कः, एङ्। तस्मात् परतः अर्चेत्यस्य अकारः अस्त्येव खलु। अतः पूर्वपरयोः स्थाने पूर्वरूपम् एकादेशः भवति इति। एवं खलु। अतः शिवोर्च्यः इति प्रयोगः सिद्धः भवति इति। एवं किल। इदानीं प्रकृते वर्तन्ते कानिचन प्रत्युदाहरणानि। येषु प्रत्युदाहरणेषु एव इदानीम् अग्रे अतोरोरप्लुतादप्लुते इति सूत्रस्थाः महान्तः विशेषाः अस्माकं कृते सन्ति बोध्यमानाः ग्रन्थकारेण। सर्वादौ तत्र पृच्छति, अतः इति तपरः किम् इति। नाम अतोरोरप्लुतादप्लुते इत्यत्र अतः इति खलु इति तपरकरणं खलु कृतं वर्तते। तत् कुतः? तस्य तपरकरणस्य प्रयोजनं किम् इति पृच्छति। एवं खलु। तर्हि तत्र कथयति, मूलेव देवा अत्र, तत्र कथयति देवास अत्र इति स्थिते। कथं देवास इति लब्धम्? अतः इति चेत् देव इति शब्दात् प्रथमाविभक्तेः द्विवचने जस् प्रत्ययः, तस्य किम् अवशिष्यते? अस् इति अवशिष्यते। एवं खलु। तस्य ततः किं तत्र भवति? देव अस् इत्यवस्थायां तदेव प्रथमयोः पूर्वसवर्णः इत्यनेन पूर्वसवर्णदीर्घः भवति, देवास् इति लभ्यते। एवं खलु। तर्हि देवास अत्र इति स्थिते, नाम एषा स्थितिः एवं लभ्यते। कथयति, सस्यरुः, केन? सजुषोरुः इत्यनेन देवारु अत्र इति स्थितिः। कथयति, तस्य दीर्घाकारात् परत्वात्
अतः परत्वाभावादुत्पन्न नाम इदं खलु पृष्टमासीत् नाम अतः इति पदग्रहणं कुतः क्रियते सूत्रे इति चेत् तद् एतदर्थमेव क्रियते। किमर्थम् इति चेत् ह्रस्वात् अकारात् परतः यः रु तस्य एव उत्वं दीर्घात् अकारात् अथवा आकारात् परतः यः रु तस्य तु उत्पन्न भवति इति कथयति। किन्तु भो भगो अगो इति यत्वे लोपशाकल्यस्य इति भावः। परन्तु अग्रे पठिष्यते यत् सूत्रं किं भो भगो अगो अपूर्वस्य योषि इत्यनेन अस्य रु इत्यस्य लोपः यकारादेशः क्रियते। का स्थितिः जायते देवा य अत्र ततः सूत्रं यत् पूर्वं पठितं लोपशाकल्यस्य तेन प्रकृते अस्य यकारस्य लोपो भवति देवा अत्र इति लभ्यते इत्यर्थः। अतः प्रकृतेऽपि उत्वं यथा न स्यात् रोः यतः प्रकृतेऽपि उत्वं रोः यदि उत्वं स्यात् ततः परं गुणः स्यात्। देवा उ अत्र इत्यत्र गुणः स्यात् देवो अत्र पुनः प्रकृतेऽपि पूर्वरूपम् एकादेशः स्यात् देवोऽत्र इति अनिष्टः प्रयोगः बहुवचनेऽपि स्यात् तन्मा भूत्। अतः दीर्घात् आकारात् परतः विद्यमानस्य रोः उत्वं यथा न स्यात् तदर्थं प्रकृते उत्वं नाम तदर्थं प्रकृते अतः इति पठनीयम् इत्यर्थः। सम्यक् इति एकं प्रथमं प्रत्युदाहरणम्। अग्रे द्वितीयं प्रत्युदाहरणं कथयति किम् अति इति तपरः किम्। इदानीं तु अतः इति तपरः किम् इत्युक्तं खलु नाम तपरकरणस्य प्रयोजनं वयं जानीमः खलु तत्परस्तत्कालस्य द्विः तपरकरणं श्रूयते सूत्रे अतोरोरप्लुतादप्लुते नाम प्रकृते एङ्गपदान्तात् अति इत्यस्मात् अति इत्यस्यापि अनुवर्तनं भवति खलु। अतः अनुवृत्तस्य अति इति पदस्य किं प्रयोजनम् इति एवं खलु। तर्हि तत्र कथयति श्व आगन्ता नाम प्रश्नः कः ग्रन्थकारस्य सः अवगतः खलु नाम अति इति तपरः किम् अर्थात् परतः अपि ह्रस्वः अकारः एव अपेक्षितः नाम अयं रुः ह्रस्वात् अकारात् परः अपेक्षितः सत्यं परन्तु अस्मात् रोः परतः अपि ह्रस्व अकारः एव अपेक्षितः इति खलु। इति चेत् सत्यं परन्तु प्रकृते तत्र यदि ह्रस्वः अकारः अस्मात् रोः परतः नास्ति अन्यत् सर्वमपेक्षितं यद्यद् तत्सर्वम् अस्ति यदि तर्हि अपि अत्र रोः स्थाने उत्पन्न भवति। तदर्थं प्रत्युदाहरति किं श्व आगन्ता इति तत्र कथयति श्वसि आगन्ता इति स्थिते एवं खलु। श्वस्तनदिवसस्य कथनाय अथवा आगामिदिवसः यः भवति तत् कथनाय अव्ययम् उपयुज्यते किं श्वस् इति। अतः श्वस् आगन्ता इति स्थिते सस्य रुः अर्थात् श्वस् इत्यत्र विद्यमानः यः सकारः तस्य रुत्वं भवति। श्वरु आगन्ता इति जायते तत्र कथयति इदानीं पश्यन्तु श्वरु आगन्ता इत्यत्र अकारात् तु परतः वर्तते रु एवं किल परन्तु तस्मात् परतः ह्रस्वः अकारः नास्ति। तस्मात् परतः कः वर्तते दीर्घः आकारः वर्तते आगन्ता इति लुटः प्रयोगः लुट्लकारस्य क्रियापदम् अथवा शत्रन्तप्रयोगोऽपि भवितुम् अर्हति। आङ् उपसर्गपूर्वक गम् धातोः शत्रुप्रत्ययः आगन्ता इति भवतु परन्तु प्रकृते लुटः एव इदं क्रियापदं वर्तते लुट्लकारस्य भवतु नाम अग्रे उच्यते सस्य रुः ततः अग्रे तदेव तस्य ह्रस्वाकारपरकत्वाभावात् उत्पन्न इति तस्य नाम रोः तस्य नाम कस्य रोः ह्रस्वाकारपरकत्वाभावः प्रकृते वर्तते नाम अस्मात् परतः ह्रस्वाकारः नास्ति। तत्र तपरकरणम् अतीति यत् पदम् अनुवृत्य स्वीकृतम् अनुवर्तितं
तत्र तप्रकरणेन ज्ञायते ह्रस्व एव अकारः परतः अपेक्षितः इति, वा न वा? प्रकृते तु दीर्घः अस्ति, अतः न भवति, नाम उत्तुङ् न भवति। तर्हि किं भवति तदुच्यते। किन्तु यत्तुन् लोपश्च, अर्थात् भो भगो अगो अपूर्वस्य योषि इत्यनेन तस्य रोः स्थाने यकारादेश एव भवति। अतः यकारादेशे सति तत्र लोपशाकल्यस्य, लोपश्च इत्यनेन किं, लोपशाकल्यस्य इत्यनेन तस्य लोपः भवति। अतः श्व आगन्ता इति श्रूयते। सम्यक्। अतः श्व आगन्ता इत्यत्रापि रोः उत्तुं यथा न स्यात्, तदर्थं तत्र अति इति उच्यते इति भावः। समीचीनम्। ततः अग्रे कथयति एहीति, अर्थात् मूले अग्रिमं प्रत्युदाहरणम् उपस्थाप्यमानं वर्तते, तद्द्रष्टव्यं। किं कथयति पश्यन्तु। अप्लुतात् किम् एहि सुस्रोत अत्र स्नाहि, एवं खलु। नाम अप्लुतात् इति कुतः उच्यते? अतो रोः अप्लुतात् इति किल उच्यते? तर्हि तत्र अप्लुतात् इति विशेषणं कुतः? तदर्थमुच्यते किं, एहि सुस्रोत अत्र स्नाहि। तर्हि तत्र उच्यते सुस्रोतस् शब्दः कस्यचित् संज्ञा, एवं खलु, कस्यचित् नाम सुस्रोतस् इति। तत्र उच्यते सम्बुद्धेर्हल्ङ्यादिलोपः, नाम सम्बुद्धौ सुप्रत्ययः आयाति। स्रोतस् इति शब्दात् सुप्रत्ययः लभ्यते। तस्य हल्ङ्याभ्यो दीर्घात् सुतिस्पृक्तं हल् इत्यनेन लोपः भवति। किम् अवशिष्यते? सुस्रोतस् इत्येव अवशिष्यते। अग्रे कथयति दूराद्धूते च इति टेः प्लुतः, पठितं खलु पूर्वं। तेन दूरात् सम्बोधने गम्ये टेः प्लुतः, सुस्रोतस् इत्यत्र टीकः, टिः कः, अस्, तत्रापि अचः खलु प्लुतः भविष्यति। कया परिभाषया? अचश्च इत्यनया। तर्हि प्लुतः जातः। तर्हि सुस्रोतस् इति। सस्य रुः केन? सजुषो रुः इत्यनेन रुत्वं सुस्रोतर अत्र इति स्थितिः अस्ति। का स्थितिः अस्ति? सुस्रोतर अत्र, व्याख्यातप्रदर्शयन् अस्ति इति स्थिते प्लुतात् परस्य रोः उत्वनिवृत्तये अप्लुतादिति पदमित्यर्थः। नाम प्रकृते प्लुतात् परतः वर्तते कः? रेफः, रुः प्लुतात् परतः वर्तते। कस्यां स्थितौ? सुस्रोतर अत्र इत्यवस्थायाम्, अस्याम् अवस्थायां प्लुतात् परतः वर्तते रु। अतः प्रकृते अस्य रोः उत्तुं यथा न स्यात्, एतदर्थं तत्र अप्लुतादित्युक्तम्। अप्लुतादिति यदि नोच्येत तर्हि प्रकृते प्लुतात् परस्यापि रोः उत्तुं स्यात्। ततः प्लुतः यः अकारः अयञ्च उकारः अनयोः गुणः स्यात्। सुस्रोतो अत्र पूर्वरूपे सति सुस्रोतोऽत्र इति अनिष्टः प्रयोगः प्रकृते स्यात्। अयं तु प्रयोगः नापेक्षितः। प्रयोगः सुस्रोता अत्र स्नाहि इत्येवापेक्षितः। नाम रोर्लोप एव अपेक्षितः। अत्र रोः उत्तुं नापेक्षितम्। अत एव प्रकृते प्लुतात् परस्य रोः उत्तुं यथा न स्यात्, तदर्थमेव प्रकृते अप्लुतात् इत्युक्तं। सम्यक्। एतावता ज्ञायते, स्पष्टम् इति अहं भावयामि। परन्तु इदानीं काचित् स्थिरा बुद्धिः कर्तव्या, यतः अग्रे विशिष्टाः केचन विचाराः अत्र सन्ति। तत्र पौर्वापर्यमेतावता
यत्किमपि अस्माभिः पठितम् अतोरोरप्लुताद् इति सूत्रविषये तत्सर्वमपि बुद्धौ युगपत् संस्थाप्य अग्रिमाः विचाराः अत्र कर्तव्याः स्युः, अग्रिमाः विचाराः। अन्यथा इतः अग्रे विद्यमानस्य सिद्धान्तस्य कदाचित् अवगमनं न स्यात्, परन्तु एकैकोऽपि विचारः ध्यानेन श्रुतश्चेत् निश्चयेन अवगमनं भविष्यति। व्याख्याता स्वयं अस्ति अस्मान् प्रवेशयन्नस्ति अग्रे। प्रकृते प्रत्युदाहरणं दत्तं खलु, किं सुस्रोत अत्र, नाम प्रकृते अपि रोः उत्पन्नं न स्यात्, एतदर्थम् अप्लुतादित्युक्तम्। तत्रैव पूर्वपक्षिणः आक्षेपः अस्ति। अधुना कथयति किं, नन्वत्र रोः अतः परत्वाभावादेव उत्वनिवृत्तिसिद्धेः अप्लुतादिति व्यर्थमेव इत्यतः आह। एवं खलु, नाम प्रकृते रुः यः वर्तते, क्व श्रोता रु अत्र इत्यत्र यः रुः वर्तते सः अतः परतः नास्ति खलु। एवं खलु, यथा अतो रोरप्लुताद्, अतो रो नाम अतः परतः सः स्यात्, ह्रस्वात् अकारात् परतः स्यात्। प्रकृते कः कीदृशः अकारः वर्तते, प्लुतः अकारः वर्तते। ह्रस्वो अस्ति वा, नास्ति खलु। तदेव उच्यते रोः अतः परत्वाभावादेव उत्वनिवृत्तिसिद्धेः, नाम उत्वस्य निवृत्तिः सिद्धा भवति। एवं खलु, तर्हि अतः इत्यनेन वचनेन एव उत्वस्य निवृत्तिः सिद्धा भवति, यतः सः ह्रस्वात् अकारात् परतः सः रुः नास्ति, सः तु प्लुतात् परतः अस्ति। अप्लुतादिति व्यर्थम् एव। तर्हि अप्लुतादिति वचनस्य का वा अपेक्षा, अप्लुतादिति वचनं व्यर्थमेव खलु इत्यत आह। भोः, व्यर्थं नास्ति, अतीव विचिन्त्य तत्र सूत्रकारेण इदम् उक्तं वर्तते, भवता इतोपि श्रोतव्यं ज्ञातव्यं च वर्तते। अतः उच्यते अत आह। अतः कथयति, किं कथयति पश्यन्तु, प्लुतस्य असिद्धत्वात् अतः परोऽयमिति। नाम प्लुतस्य असिद्धत्वं प्रकृते वर्तते, तस्य असिद्धत्वात् अतः नाम अकारात् परतः एव अत्र अयं रुः वर्तते इत्यर्थः। एवं खलु, वा न वा? उत्वं केन कर्तव्यम्? उत्वम् अतोरोरप्लुतादप्लुते इत्यनेन कर्तव्यम्। एवं खलु, प्रकृते प्लुतः केन विहितः? प्रकृते प्लुतः दूराद्धूते च इत्यनेन विहितः। सः क्व अष्टाध्याय्याम् इति चेत् त्रिपाद्याम्, वा न वा? उत्वविधायकं शास्त्रं क्व इति चेत् सपादसप्ताध्याय्याम्। तद्दृष्टौ तु प्रकृते प्लुतविधानं यद् कृतं वर्तते तन्नास्ति एव। अतोरोरप्लुतादप्लुते इत्यस्य दृष्टौ प्रकृते प्लुतस्तु नास्ति एव, वा न वा? तद्दृष्टौ प्लुतः प्रकृते नास्ति एव। अतः प्रकृते अतः परतः अयम् उकारः अस्ति कस्य? उत्वस्य दृष्टौ। प्रकृते प्लुतः मध्ये नास्ति, कुतः? असिद्धत्वात्। अतः तन्निवृत्त्यर्थम् अप्लुतादिति आवश्यकम् इति वदति पूर्वपक्षी। एवं खलु, पुनः पश्यन्तु व्याख्यातारम्। उत्वे कर्तव्ये प्लुतस्य असिद्धत्वात् अतः परोऽयं रुः, नाम अकारात् परतः अयं रुः वर्तते, अतस्तस्य उत्वे प्राप्ते तन्निवृत्त्यर्थम् अप्लुताद् इति आवश्यकं, नाम अकारात् परतः एव पश्यति। अतोरोरप्लुतादप्लुते इति सूत्रम् अकारात् परतः एव अत्र विद्यमानं रुत्वं पश्यति। रुत्वं तु असिद्धं न, कथं नासिद्धम् इति पूर्वमुक्तमेव वर्तते। रुत्वम् अनूद्य उत्वविधेः सामर्थ्यात् इति। एवं खलु, अतः तस्य उत्वे प्राप्ते तन्निवृत्त्यर्थम् अप्लुतादिति आवश्यकं, नाम प्रकृते रुत्वस्य निषेधः स्यात्, तदर्थम् अप्लुतादिति वचनं कर्तव्यम्। एतदर्थं सूत्रकारेण अप्लुतादिति वचनं कृतं वर्तते इत्युच्यते। सम्यक्, इदानीम् अत्र पुनः पूर्वपक्षः अस्ति।
पूर्वपक्षी इतोपि न सन्तुष्टः। भोः किं भोः भवान् कथयति उत्वस्य दृष्टौ प्लुतः असिद्धः, अतः प्रकृते रोः उत्वनिवारणाय अप्लुतादिति वक्तव्यं। किं भोः एवं कथं भवितुमर्हति? यदा अप्लुत एव नास्ति, तत्र उत्वदृष्टौ अप्लुतः एव नास्ति, तर्हि प्रकृते रोः वारणाय अप्लुतादिति वचनेनपि किं सेत्स्यति वा न वा? उत्वविधौ प्लुतविधानमेव नास्ति, तर्हि अप्लुतादिति विशेषणेन किं सेत्स्यति भोः? तथापि न सिद्धं खलु। अप्लुतादिति तदा युज्यते स्म यदि प्रकृते यः अप्लुतः वर्तते, नैव, यः प्लुतः वर्तते सः प्लुतः यदि सिद्धः भवति स्म उत्वस्य दृष्टौ। परन्तु उत्वम् अर्थात् सपादसप्ताध्यायी तद्दृष्टौ दूराद्धूते च इति सूत्रं तु असिद्धम्। अतः भवता अप्लुताद् इति दलप्रयोजनस्य या युक्तिः प्रकृते उच्यमाना वर्तते, सा युक्तिः प्रबला नास्ति। अतः अप्लुतादिति ग्रहणं न कर्तव्यम्, अतः इत्येव वक्तव्यं। तेनैव प्रकृतेरोः उत्वं निवृत्तं भविष्यति। तदैव अग्रे कथयति व्याख्याता, पश्यन्तु। ननु अप्लुतादित्युक्तेऽपि, अप्लुतादिति कथयामश्चेदपि रोः उत्वमत्र दुर्वारं, नाम रोः उत्वं प्रकृते वारयितुं न शक्यते, तस्य निवारणं दुश्शकम् इति। कुतः? उत्वे कर्तव्ये प्लुतस्य असिद्धतया। उत्वे कर्तव्ये प्लुतः तु असिद्धः एव वर्तते। अप्लुतात् परत्वस्यापि अप्लुतात् परत्वस्यापि सत्त्वात् इत्यतः, अप्लुतात् परस्य एव तत्र रोः सत्त्वम् अर्थात् विद्यमानता भवति खलु। अतः कथं वा अत्र ऋत्वस्य निवारणं करिष्यति? अतः एतादृशे पूर्वपक्षे उपस्थापिते प्रकृते उच्यते किम्? अप्लुतादिति। मूले पश्यन्तु किमुक्तम्? अप्लुतादिति विशेषणे तु तत्सामर्थ्यान्नासिद्धत्वम् इति। नाम प्रकृते अप्लुतादिति विशेषेण, नाम अतः इत्यस्य कृते अप्लुतादिति विशेषणं सूत्रे सूत्रकारेण प्रदत्तं वर्तते खलु। सामान्य सरलम् अर्थं कथयामि, ततः व्याख्यायां प्रवेक्ष्यामः। अतीव ध्यानेन श्रोतव्यम्। नाम अप्लुतादिति विशेषणम् अतः इति पदस्य कृते प्रदत्तं वर्तते सूत्रकारेण। तद्विशेषणसामर्थ्यात् ज्ञेयं यत् उत्वविधेः दृष्टौ प्लुतविधिः असिद्धः न भवति, सिद्धः एव भवति। यथा उत्वविधेः दृष्टौ ऋत्वविधिः सिद्धः भवति खलु। तद्वत् तत्रापि काचित् युक्तिः एव खलु आश्रिता। तद्वत् प्रकृते अपि उत्वविधेः दृष्टौ अर्थात् अतोरोर्प्लुतादप्लुते इति विधेः दृष्टौ प्लुतोऽपि सिद्धः एव वर्तते। प्लुतः सिद्धः यदि वर्तते तर्हि प्रकृते प्लुतः सिद्धः एव अस्ति। प्लुतः सिद्धः एव अस्ति यदि, तर्हि अप्लुतादिति विशेषणम् अपेक्षितम् वा न वा इत्युच्यते। अत्र पुनः व्याख्याता अत्र स्वकीयं पक्षं स्थापयिष्यति, परन्तु सद्यः तस्य समाधानम् एवम् अग्रे प्रदीयमानम् अस्ति। पश्यन्तु, व्याख्यातारमनुसरामः। अप्लुतादिति विशेषणे तु तत्सामर्थ्यान्नासिद्धत्वमिति अग्रे उच्यते। यदि उत्वे कर्तव्ये प्लुतस्य असिद्धत्वं, तर्हि अप्लुतादिति विशेषणं व्यर्थं स्यात् एवमुच्यते। व्यर्थं खलु तत् स्यात्। कथयति? दत्तेऽपि विशेषणे प्लुतस्य असिद्धतया, एवं खलु। विशेषणं तु यदा प्रदत्तं तदा प्लुतस्य असिद्धतया अप्लुतात् परस्यापि सत्त्वेन उत्वप्राप्तिदोषतादवस्थ्यात् इति। एवं खलु। नाम दत्तेऽपि विशेषणे, नाम प्रकृते यदि विशेषणं प्रदत्तं चेदपि प्लुतस्य असिद्धतया, एवं खलु। नाम प्लुतः यदि असिद्धः वर्तते,
खलु। अप्लुतात् परत्वस्यापि सत्त्वेन, नाम अप्लुतात् परतः अपि अस्य रोः विद्यमानत्वेन उत्वप्राप्तिदोषतादवस्थ्यात्, नाम उत्वस्य प्राप्तिस्तु तथापि तत्र भवत्येव, उत्वं च तत्र नापेक्षितम्। अतः परकत्वं खलु रोः लप्स्यते, रुः अतः परकत्वं तदा लप्स्यते। अतः उत्वस्य तु प्राप्तिः तथापि तत्र स्थास्यत्येव। उत्वप्राप्तिदोषतादवस्थ्यात्, नाम उत्वप्राप्तेः दोषस्य सा अवस्था तत्र पुनरपि स्थिता एव भवति खलु, तादवस्थ्यं तत्र वर्तते एव। अतः कथयति, अतः अप्लुतादिति विशेषणसामर्थ्यात्, नाम अतः एव अत्र अप्लुतादिति विशेषणसामर्थ्यं यत् प्रकृते प्रदत्तं, विशेषणं यत् प्रदत्तं वर्तते अतः इत्यस्य कृते, तत्सामर्थ्यात् प्लुतस्य नासिद्धत्वम् इति विज्ञायते इत्यर्थः। अतः प्रकृते प्लुतः असिद्धो न भवति, प्लुतस्य प्रकृते असिद्धत्वं न भवति इति विज्ञायते। इति अप्लुतात् इति विशेषणेन एव विज्ञायते। यतः यदि भवान् प्रकृते कथञ्चित् असिद्धत्वं, नाम असिद्धत्वं भवति इति वारयति, तथापि अतः परकत्वात् रोः उत्वं भवत्येव खलु, स च दोषः, प्रकृते उत्वं नापेक्षितं, वा न वा? अतः प्रकृते विज्ञायते यत् प्रकृते अप्लुतादिति विशेषणं यत् सूत्रकारेण प्रदत्तं तेन विज्ञायते उत्वविधेः दृष्टौ प्लुतस्य सिद्धत्वमेव, असिद्धत्वं नास्ति। सिद्धत्वं यदि वर्तते तर्हि प्रकृते प्लुतः सिद्धः अस्ति इति कृत्वा प्लुतः परतः अयं रुः भवति इति कृत्वा अतोरोरप्लुतादप्लुते इत्यस्मात् इत्यनेन प्रकृते उत्वं कर्तुं न शक्यते इति ज्ञायते, इति विज्ञायते। अतः सूत्रकारेण अत्र यद् विशेषणं प्रदत्तं तद्विशेषणसामर्थ्यादेव प्रकृते उत्वं विधेयम्, उत्वस्य निवृत्तिः विधेया इति अर्थः। एवं खलु। एतावान् विचारः प्रकृते अतीव अवधानेन धारणीयः। यदा एतावान् विचारः यदि स्पष्टः, ततः परमेव अग्रे पुनः या पङ्क्तिः मूले उक्ता वर्तते विशेषेण, तस्याः स्पष्टता भविष्यति, नान्यथा। समीचीनं। तर्हि अग्रे कथयति व्याख्याता, नाम पूर्वपक्षी इतोपि न सन्तुष्टः। सः कथयति, नन्वेवमपि अप्लुतादिति व्यर्थं। भोः, भवता दत्तं स्यात्, नाम विशेषणसामर्थ्यात् प्लुतः सिद्धः अस्ति उत्वविधौ, विधायकस्य शास्त्रस्य दृष्टौ प्लुतविधानं सिद्धम् अस्ति इति यद् भवता उच्यमानं वर्तते, तथापि अप्लुतादिति व्यर्थमेव। कुतः? प्लुतात् परस्य रोः अतः इति तप्रकरणादेव उत्वनिवृत्तिसिद्धेः, न वा? सिद्धमस्ति, अङ्गीकरोमि, सिद्धं नाम प्लुतः सिद्धः अस्ति, अङ्गीकरोमि, तथापि अतः एतावता एव वचनेन खलु कार्यं सेत्स्यति, वा न वा? अतोरोः अतोरोः अप्लुते, अप्लुतात् इति ग्रहणं न करोति चेदपि अङ्गीकरोमि, सिद्धः अस्ति एषः प्लुतः इति मया अङ्गीक्रियते, तथापि अप्लुतात् इत्यस्य अपेक्षा नास्ति। यदि सिद्धः तर्हि अतः इत्यनेनैव खलु निवृत्तिः, यतः ह्रस्वात् अकारात् परतः एषः रुः न लप्स्यते, एषः तु प्लुतात् परतः लप्स्यते, प्लुतात् च परतः विद्यमानस्य स्वतः एव निवृत्तिः भविष्यति। अतः इत्यत्र तपरकरणसामर्थ्यात्, तदेव व्याख्याता पुनः अपि नाङ्गीकरोति। न न न भवतः मते युक्तिः नास्ति। अतः इदं पुनः पक्षम् उपस्थापितवान्, पुनः पठन्तु। नन्वेवमपि अप्लुतादिति व्यर्थं, कुतः? प्लुतात् परस्य रोः अतः इति तप्रकरणादेव उत्वनिवृत्तिसिद्धेः इत्युच्यते। एवं खलु। तत्र कथयति, न च उत्वे कर्तव्ये, व्याख्यातुः एव इदं वचनं, न च उत्वे कर्तव्ये प्लुतस्य असिद्धत्वात् अतः परत्वस्यापि सत्वात् उत्वं स्यादिति वाच्यम्।
नाम उत्वे कर्तव्ये प्लुतस्य असिद्धत्वात्, नाम प्लुतस्य असिद्धत्वं स्यात् उत्वे कर्तव्ये। प्लुतः तु असिद्धः न, अधुनैव प्रतिपादितं खलु यत् विशेषणसामर्थ्यात् प्लुतः सिद्धः इति। तदेव कथयति प्लुतस्य असिद्धत्वात् अतः परत्वस्यापि, एवं खलु, नाम अकारात् परत्वस्यापि सत्वात् उत्वं स्यादिति वाच्यं। नाम प्रकृते उत्वमेव भवतु नाम इति वाच्यं। नाम प्लुतः असिद्धः भवतु, अकारात् परतः विद्यमानस्य अस्य रोः उत्वं स्यात् इत्यपि न वक्तव्यम्। तपरकरणसामर्थ्यादेव, एवं खलु, नाम तपरकरणं यद् कृतं वर्तते तत्सामर्थ्यादेव प्लुतस्य असिद्धत्वाभावविज्ञानेन, नाम प्लुतस्य तपरकरणसामर्थ्यादेव प्रकृते प्लुतस्य असिद्धत्वस्य अभावविज्ञानेन, नाम प्लुतस्य असिद्धत्वं प्रकृते नास्ति, प्लुतस्य सिद्धत्वमेव वर्तते इति। यद्भवता, नाम अस्य भावः एषः, यद्भवता अप्लुतात् इति विशेषणेन अत्र सिद्धत्वं प्रतिपाद्यमानं वर्तते, तद् अतिथि तपरकरणेनैव विज्ञाप्यताम्, एवं खलु। अतः परत्वाभावेन एव, नाम अकारात् परतः न भवति एषः कः रुः इति, अतः परत्वाभावेन एव उत्वनिवृत्तेः, नाम उत्वस्य निवृत्तिः या वर्तते तस्याः सम्भवात्, नाम तस्याः सम्भवः अत्र भवत्येव खलु इति पूर्वपक्षिणा एव एतावता आक्षिप्तं वर्तते। इत्यतः आह अतः कथयति, किं कथयति, नाम तस्यापि समाधानं ददाति। भोः तिष्ठतु तिष्ठतु, एवं भवान् कथं वा प्लुतात् इति एतावत् दीर्घं वचनं सूत्रकारस्य व्यर्थं कर्तुं शक्नोति? तिष्ठतु, शृणोतु। किं कथयति, तपरकरणस्य तु न सामर्थ्यम् इति। मूले उक्तं खलु, तपरकरणस्य तु न सामर्थ्यं, कथयति प्लुतस्य असिद्धत्वाभावसाधने, नाम यथा प्लुतस्य असिद्धत्वाभावस्य साधनम् अप्लुतात् इति विशेषणबलात् अस्माभिः क्रियते, तादृशप्लुतस्य असिद्धत्वाभावसाधने तपरकरणं, नाम अतः इत्यत्र यत् तपरकरणं वर्तते तस्य तपरकरणस्य तु सामर्थ्यं नास्ति, अप्लुतात् इति विशेषणस्यैव सामर्थ्यम् अस्ति। अत्र अतः इत्यत्र अतिथि तपरकरणस्य सामर्थ्यं नास्ति। कुतः? तदेव अग्रे कुत इत्यतः, नाम कुतः तदपि शृणोतु। दीर्घनिवृत्त्या चरितार्थत्वात् नाम तेन तु यत्र वारणं कर्तव्यमासीत् रोः उत्वस्य, तत्र तस्य चारितार्थ्यं जातं। क्व? दीर्घनिवृत्त्या नाम दीर्घात् परस्य रोः उत्पन्ना स्यात्, तत्र तस्य चरितार्थता जाता। यदि क्वापि अस्य तपरकरणस्य अवकाश एव न भवति स्म, तर्हि अङ्गीकरोमि स्म प्रकृते प्लुतात् परस्य रोः उत्वनिवारणाय अथवा प्लुतस्य सिद्धत्वज्ञापनाय, सिद्धत्वसाधनाय प्रकृते अतः इत्यत्र तपरकरणस्य चारितार्थ्यं वर्तते, तदा अङ्गीकरोमि स्म। यदि अन्यत्र क्वापि अस्य अवसरः एव नास्ति, परन्तु अस्य तु अवसरः, अस्मै तु तपरकरणाय तु अन्यत्र अवसरः लब्धः एव वर्तते खलु। क्व? दीर्घनिवृत्त्या। देवा अत्र प्रकृते दीर्घात् परतः न भवतु, रोः उत्वं दीर्घात् परतः न भवतु, एतदर्थं तत्र तस्य चारितार्थ्यं सफलतया प्रवृत्तं खलु। अतः तत्र अस्य चारितार्थ्यं प्रवृत्तम्, अतः अधुना अस्य प्रकृते सामर्थ्यं नास्ति। स्थलद्वयेपि आगत्य कार्यं पश्येत् तपरकरणम् इति तावत् सामर्थ्यम् अस्य नास्ति। दीर्घस्यापि निवृत्तिं कुर्यात्, प्रकृते प्लुतस्य सिद्धत्वं विधाय पुनः प्लुतस्य सिद्धत्वं विधाय पुनः प्लुतात् परतः विद्यमानस्य रोः अपि उत्वस्य निवारणं कुर्यात्, एतत् स्थलद्वये अपि कार्यं कर्तुं तस्य सामर्थ्यं नास्ति। एकत्र सामर्थ्यं सम्प्राप्य अपरत्र, अस्तु अपरत्र प्लुतात् परतः विद्यमानस्य रोः उत्वस्य निवारणम् एव यदि अभविष्यत् तर्हि अङ्गीकुर्मः स्म, परन्तु तत्र आदौ प्लुतस्य रोः उत्वनिवारणात् पूर्वं प्लुतस्य सिद्धत्वम् अपि साधनीयं वर्तते। प्लुतस्य च सिद्धत्वसाधनाय अस्य शक्तिः क्षीणा भवति, तावत् बलवत् नास्ति भोः एतत् तपरकरणम्। तदेव कथयति दीर्घनिवृत्त्या चरितार्थत्वात्। तदेव अग्रे पश्यन्तु।
देवा अत्र इत्यादौ दीर्घव्यावृत्त्या लब्धप्रयोजनकत्वादित्यर्थः। नाम अस्य तत्र प्रयोजनं लब्धं वर्तते, तत्र दीर्घस्य व्यावर्तनं नाम अपाकरणं कर्तुम् अस्य प्रयोजनं तत्र अस्मै लब्धं वर्तते। एवं खलु। अतः तत्र निवारणं कृतं वर्तते, पुनः अत्र आगत्य तस्य प्रवृत्तिः न भवति इति। एवं खलु। तत्र अग्रे कथयति येन विना यद् अनुपपन्नं तत् तस्य गमकम् इति। एवं खलु। नाम येन विना यत् उपपन्नं नाम उत्पन्नं भवति तत् तस्य गमकं भवति। नाम येन विना यत् अनुपपन्नं, येन विना यत् न अनुपपन्नं, नाम येन विना यस्य उत्पत्तिः न जाता एतावता, तत् तस्य गमकं भवति। तत्र उदाहरति, नाम एतस्य न्यायस्य उदाहरणं ददाति। यथा दिवा अभुञ्जानस्य पीनत्वं, रात्रिभोजनं विना अनुपपद्यमानं रात्रिभोजनस्य गमकं भवति। रात्रिभोजनस्य गमकं यथा कश्चन पीनो देवदत्तः दिवा न भुङ्क्ते इति कथयामः। एवं किल। किं भोः, पीनः एषः देवदत्तः, पीनः नाम स्थूलः, एषः देवदत्तः स्थूलः दिवा न खादति, तर्हि कथं वा एषः स्थूलः इति चेत् आम्, निश्चयेन एषः रात्रौ सम्यक् आकण्ठं भुक्त्वा शेते, अतः एव स्थूलः। दिवा न खादति इति तेन किम्, रात्रौ तु सम्यक् खादति खलु इति। एवं किल। अतः प्रकृतेपि तथा वर्तते। अग्रे कथयति प्रकृते तु प्लुतस्य असिद्धत्वेपि, एवं खलु, प्लुतस्य असिद्धत्वे अपि अतः इति तपरकरणं देवा अत्र इत्यादौ दीर्घव्यावृत्तिरूपं प्रयोजनं लब्ध्वा उपपद्यमानं कथं प्लुतस्य असिद्धत्वाभावं गमयितुं शक्नुयादिति भावः इति। अतः इति तपरकरणस्य सामर्थ्यं प्रकृते न भवति इति वा न वा। नाम प्रकृते प्लुतस्य सिद्धत्वसाधनाय तपरकरणस्य सामर्थ्यं नास्ति, परन्तु तत्र दीर्घादिषु निवृत्त्यर्थं तस्य सामर्थ्यं तत्रैव च चारितार्थ्यं तस्य वर्तते इति। आम्, प्रकृते च यः न्यायः वर्तते तस्य न्यायस्य अत्र सङ्गतिः कर्तव्या। किमुक्तं नाम येन विना यद् अनुपपन्नं तत्तस्य गमकं, तस्य नाम येन विना यत् न उत्पद्यते तस्य एव गमकं भवति। येन विना तस्य उत्पत्तिः न जायते, अर्थात् येन एव तस्य उत्पत्तिः जायते इति। प्रकृतेपि दीर्घव्यावृत्त्यर्थं प्रकृते तपरकरणस्य उपपत्तिः अथवा उत्पत्तिः जाता वर्तते। तद् प्लुतस्यापि सिद्धत्वं साधयेत् इति न भवितुम् अर्हति, न च साधयति। तत् प्लुतस्यापि सिद्धिः न साधयति, तर्हि किं तस्य प्रयोजनमेव नास्ति वा? तर्हि तपरकरणं नास्त्येव वा इत्येत अस्ति। कुतः? दीर्घस्य निवृत्त्यर्थं। देवदत्तः दिवा न भुङ्क्ते इत्येतत् सः स्थूलः एव न स्यात् वा? न खलु। स रात्रौ सम्यक्तया भुङ्क्ते, रात्रौ तस्य सम्यक्तया। अतः दीर्घव्यावृत्तिः यत्र या वर्तते सा वर्तते रात्रिभोजनं। यत्र अस्य प्रवृत्तिः न भवति, अर्थात् प्लुतस्य सिद्ध्यर्थं, तद् वर्तते दिवा अभोजनं। देवदत्तः स्वयं तपरः वर्तते, तपरकरणम्, अतः इत्यत्र तपरकरणं वर्तते। अतः प्लुतस्य सिद्ध्यर्थम् एतन्न प्रवर्तेत, नाम सामर्थ्याभावात्, परन्तु दीर्घनिवृत्त्यर्थं तु अस्य चारितार्थ्यं वर्तते एव खलु। अतः अस्मिन् प्रसङ्गे आनीय अत्र एषः न्यायः व्याख्यात्रा उपात्तः वर्तते। एवं खलु। स एव अभिप्रायः मूले, नाम दीर्घनिवृत्त्या चरितार्थत्वात्, नाम तस्य अन्यत्र चारितार्थ्यं वर्तते। यदि दीर्घनिवृत्तौ चारितार्थ्यम् एव अस्य न भविष्यत् तर्हि तु अङ्गीकरोमि स्म। तर्हि तु प्रकृते एव वयं प्लुतस्य सिद्धत्वमपि एतेन साधयामः स्म। तस्मात् परतः विद्यमानस्य रोः उत्वमपि स्वतः एव निवृत्तं भवति स्म।
परन्तु न तथा भवति इति। अत एव विचिन्त्य तत्र सूत्रकारेण अप्लुतात् इति विशेषणं प्रदत्तम्। अन्यथा एते दोषाः उपस्थिताः भवन्ति स्म। अतः अतीव अत्र पौर्वापर्यसम्बन्धपूर्वकं प्रत्येकं पङ्क्तेः समन्वयनस्य भवति काचित् महती अपेक्षा। भवतु नाम इदानीं वयम् अग्रे गच्छामः। अग्रे प्रत्युदाह्रियते पुनः अप्लुते इति किम्, अतोरोरप्लुतादप्लुते इति खलु उक्तम्। अप्लुते यस्य विशेषणं किं, यच्च कस्य विशेषणम्, अति इत्यस्य। तत्रापि साक्षात् एवमेव सर्वेपि विचाराः सम्भवन्ति। यथा अप्लुतात् अतः इत्यत्र एवमेव अप्लुते अति इत्यत्रापि तथैव विचाराः। तर्हि अप्लुते इति कुतः उक्तम् इति चेत् प्लुतभिन्नः नैव, तत्र ह्रस्वाकारभिन्नः अन्यः स्वरः परतः दीर्घः वा प्लुतो वा भवति यदि न, दीर्घनिवृत्त्यर्थं तु तप्रकरणं कृतं, परन्तु प्लुतः यदि परतः भवेत्, यदि अस्मात् रोः परतः, तदापि अस्य रोः उत्वं न स्यात्। तदर्थम् अप्लुते इति पठितम् इत्यर्थः। एवं खलु। तर्हि तत्र प्रत्युदाह्रियते तिष्ठतु पया अग्निदत्ता। कथयति अत्र पयस् इति स्थिते, पयस् अग्निदत्ता, पयस् अग्निदत्ता इति स्थिते कथयति सस्यरुः केन, स सजुषोरुः इत्यनेन तत्र विद्यमानस्य सकारस्य रुत्वं भवति। एवं किल, पयरु अग्निदत्ता इति। ततः कथयति ततः प्लुतपरकत्वाद् उत्पन्न इति। नाम प्रकृते रोः प्लुतपरकत्वं वर्तते, नाम तस्मात् परतः प्लुतः वर्तते, अतः उत्पन्न न भवति इति। एवं खलु। तर्हि तत्र अग्रे कथयति नाम अत्रापि रोः उत्पन्नं भवतु, तदर्थं तत्र अप्लुते इत्युक्तं वा न वा। अत्रापि अति इत्यनेनैव सिद्धिः इति तु न शङ्कनीयं। कुतः? यतः श्व आगन्ता इति दीर्घेषु परेषु तस्य निवृत्त्यर्थं चारितार्थ्यं भवति। अतः प्रकृते अप्लुते इत्यस्यापि तथैव सूत्रे प्रयोजनम् अवगन्तव्यं, यथा अप्लुतात् इति पञ्चम्यन्तस्य विशेषणस्य प्रयोजनम् अवगतं। सः सर्वोऽपि विचारः अत्रापि कर्तव्यः इत्यर्थः। एवं खलु। अग्रे कथयति अधुना, ननु दूराद्धूते च इति वाक्यस्य टेः प्लुतविधानात् कथमिह अग्निदत्तशब्दे आद्यवर्णस्य प्लुत इत्यत आह। अवगतं खलु। नाम दूराद्धूते च इत्यनेन वाक्यस्य टेः प्लुतविधानात्, नाम अन्त्यस्य एव खलु भवति दूराद्धूते च इत्यनेन प्लुतः। कथमिह अग्निदत्तशब्दस्य आद्यवर्णस्य अग्निदत्तशब्दे आद्यवर्णः कः? अ। तस्य प्लुतविधानं कुतः, कथञ्च इत्यत आह। नाम स्मारयति, इदं पूर्वं पठितं वर्तते तत् स्मारयति। गुरोरिति मूले पश्यन्तु। गुरोरनृतोऽनन्त्यस्याप्यैकैकस्य प्राचाम् इति प्लुतः, नाम एतेन सूत्रेण प्लुतो भवति इत्यर्थः। अतः प्रकृते इदञ्च अस्माभिः पूर्वं पठितमेव। अतः अग्नि गकारनकाररूपे संयोगे परतः प्रकृते गुरुभूतस्य अ इत्यस्य गुरोरनृतोऽनन्त्यस्याप्यैकैकस्य प्राचाम् इत्यनेन प्लुतो भवति। अतः अग्निदत्त इति प्रयोगः भवति तत्र सिद्धः। सम्यक्। एवं खलु। अतः एतावान् विचारः प्रकृते अतोरोरप्लुतादप्लुते इति सूत्रगतो भवति। सम्यक्। सूक्ष्मः विचारः, परन्तु यदि सम्यक्तया
पङ्क्तिगतपौर्वापर्यमादाय बुद्धौ युगपद् उपस्थाप्य चिन्तनं क्रियेत तर्हि अवश्यमेव विचारस्पष्टस्तत्र भवति। इदानीं वयम् अग्रिमं सूत्रं प्रविशामः। ऋत्वविधौ अर्थात् अतोरोरप्लुतादप्लुते इति ऋत्वविधौ एव अग्रिमं सूत्रम् उच्यते। उत्वविधौ क्षन्तव्यः, उत्वविधावेव अग्रिमं तत्र सूत्रम् उच्यते। तच्चैवं हसि च साक्षात् अग्रिमं सूत्रम् अष्टाध्याय्याम् अतोरोरप्लुतादप्लुते एतदनन्तरमपि तत्र उच्यते। हसि इति सप्तमी विभक्तेः एकवचनं भवति, च इति अव्ययपदं भवति। व्याख्याता कथयति अतोरोरप्लुतादिति पदत्रयम् अनुवर्तते, अतः रोः अप्लुतात्। अग्रे कथयति ऋतु उद् इत्यतः उदिति च अनुवर्तते। एवं खलु अतोरोरप्लुतादप्लुते, आम् तत्र उत् तु ऋतुत् इत्यतः एव अनुवर्तते, तत्रापि अनेनैव अनुवृत्तम्। अतोरोरप्लुतात् रोः अप्लुतात्, एवं सत्यम्। उत् इति तु ऋतुत् इत्यतः, उत् इति सूत्रे नास्ति, नाम अतोरोरप्लुतादप्लुते इत्यत्रापि नास्ति, हसि च इत्यत्रापि नास्ति, अतः उभयत्रापि अस्मादेव सूत्रात् उत् इति स्वीक्रियते। गतसूत्रेपि तथैव कृतं, सम्यक्। इत्यतः उदिति च, ततः कथयति तदाह अप्लुतादित्यादिना, नाम सूत्रार्थः द्रष्टव्यः। सूत्रार्थं पश्यामः। अप्लुताद् अतः परस्य रोः उः स्याद्धसि, स्याद्धसि केन सूत्रेण सन्धिः? झयोः न्यतरस्यां स्मरेयुः भवन्तः, गत्वा द्रष्टव्यम्। अस्तु, तर्हि किमुदाह्रियते? शिवो वन्द्यः इति। नाम इदानीं प्राक्तने सूत्रे अस्मिन् सूत्रे च एतावानेव व्यत्यासः यत् तत्र अप्लुतः अत् परतः अपेक्षितः। प्रकृते तु हस् प्रत्याहारस्थः कश्चन वर्णः परतः अपेक्षितः, तावदेव। उत्वं भवति। शिवो वन्द्यः कथयति व्याख्याता, शिवो वन्द्य इति शिवस् वन्द्य इति स्थिते सस्य रुः केन? स सजुषोरुः, सम्यक्। तस्य अत्प्रकत्वाभावात् ततः परतः अत् नास्ति। पूर्वसूत्रेण उत्पन्न प्राप्तमिति वचनमिदं, अतोरोरप्लुतादप्लुते इत्यनेन उत्पन्न प्राप्तं भवति, अतः इदं वचनम् आरब्धं। किं? हसि च इति। अतः शिव स वन्द्यः, शिव रु वन्द्यः, शिव उ वन्द्यः, ततः आदुगुणः इत्यनेन शिवो वन्द्यः इति प्रयोगः भवति तत्र सिद्धः। सम्यक्, उदाहरणं सिद्धम्। एवमेव अन्यानि अपि उदाहरणानि अत्र बहूनि अस्माभिः साधयितुं शक्यन्ते। यत्र यत्र हस् प्रत्याहारस्थं वर्णं परतः पश्येम, तत्र तत्र इमानि अन्यानि उदाहरणानि अपि अस्माभिः वक्तुं शक्यान्येव। सम्यक्। इदानीं प्रकृते यथा अन्यानि उदाहरणानि, यथा क्रीडको हसति, पाठको याति, बालो रोदिति, एवं खलु। तत्र सैनिको धावति, छात्रो लिखति, रामो गच्छति, एवं खलु। महाराजो जयते, उलूको डयते, एतादृशानि अन्यानि तदेव हस् परतः द्रष्टव्यः, सन्धिकार्यं कर्तव्यम्। अग्रे अस्माभिः उदाहरणानि च वक्तव्यानि। सम्यक्। इदानीम् अग्रे अत्र कश्चन पूर्वपक्षः उपस्थाप्यमानः वर्तते। व्याख्यात्रा तं पूर्वपक्षं पठित्वा उत्तरपक्षत्वेन तत्र समाधानं वयं करिष्यामः अग्रिमे पाठे। अद्यतनपाठः तु अस्माभिः अत्रैव उपसंह्रियते तावत्।
मङ्गलं क्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च सन्धिप्रकरणे अन्तिमः सन्धिः एषः स्वादिसन्धिप्रकरणं। स्वादिसन्धिप्रकरणस्यास्य तृतीयः पाठः अस्माकं क्रमे सम्पन्नतां गतः। अग्रिमे पाठे पुनः मिलामः। नमः सर्वेभ्यः श्रोतृभ्यः।